Mangalacharana. The prayer used for Ishwar Pranidhan exercise done by sadhakas guided by Niranjan Gogia on 19th of June 2025 at Anvil Resort. Om Namo Vidya Vihinaya Yasmita Rahitaya Cha Ragadvesha Prahinaya Nirbhayaya Namo Namaha Samahitaय शान्ताय निसंगाय निराशिषे आत्मानं जानते सम्यक् स्वस्थाय च नमो नमः संस्थितस्त्वय्यात्मा त्वमन्तरात्मनि स्थितः वितर्कविहीने हाद्ये आकाशे मे महीयताम् त्वयि मे स्ववर्मो ॐ आत्मनि मे त्वम् ॐ स्मारय स्मारय ॐ चित्तं शामय शामय ॐ स्मराणि सोऽहम् ॐ शान्तं चिन्मयमोमाम् ॐ त्वतस्थं केवलम् ॐ स्मराणि शुद्धं माम् ॐ Thank you. Thank you. Thank you.